महासङ्कल्पः। श्रीहरये नमः। कृष्ण कृष्ण गोविन्द गोविन्द। अस्य श्रीमद्भगवतो महापुरुषस्य अनिवार्यवीर्यस्य अखिललोकपरिपालनपरायणस्य सच्चिदानन्दस्वरूपस्य श्रीलक्ष्मीनारायणस्य नित्यनिरुपमनिरवधिकाप्रमेयमहामहिम्नः अशेषमहिताचिन्त्यापरिमितशक्तिवैभवेन भ्रियमाणमहाजलौघमध्ये बम्भ्रम्यमाणानां क्रमाद्दशगुणोत्तरैः पृथिव्यप्तेजो वाय्वाकाशाहङ्कार महदात्मकसप्तावरणैः परिवेष्टितानाम् अनेककोटिब्रह्माण्डानाम् अन्यतमे अस्मिन् महति ब्रह्माण्डमण्डले सकलजगदाधारादिकूर्मवराहानन्तोपरिभागप्रतिष्ठितानाम् अतलवितलसुतलतलातलरसातलमहातलपातालाख्यसप्तलोकानाम् ऊर्ध्वभागे भुवर्लोकसुवर्लोकमहर्लोकजनोलोकतपोलोक सत्यलोकाख्यषड्लोकानाम् अधोभागे इन्द्राग्नियमनिर्ऋतिवरुणवायुकुबेरेशानाख्याष्टदिक्पालपालिते अमरावती तेजोवती संयमिनी रक्षोवती सिन्धुमती गन्धवती अलकावती यशोवत्याख्याष्ट दिक्पालनगरी शोभिते ऐरावत पुण्डरीक वामन कुमुदाञ्जन पुष्पदन्त सार्वभौम सुप्रतीकाख्याश्च दिग्वेतण्डशुण्डादण्डोत्तम्भिते अनलानिल प्रत्यूष प्रभास विष्णु सोमधर ध्रुवाख्याश्च वसुविराजिते अजैकपादहिर्बुध्न्य विरूपाक्ष सुरेश्वर जयन्त बहुरूप त्र्यम्बक अपराजित वैवस्वत सावित्र हराख्यैकादश रुद्र विद्योतिते मित्र अर्यमत्वष्टृधातृ विवस्वद्वरुण भग अंशुमद् इन्द्र पर्जन्य विष्णुपूषाख्य द्वादशादित्य प्रकाशिते रविचन्द्र अङ्गारक बुध बृहस्पति शुक्र शनैश्चर राहुकेत्वाख्य नवग्रह परिराजिते आवह निवह संवह अनुवह प्रवह उद्वह परिवहाख्य सप्तमरुत्सञ्चार सञ्जीवित जीवनि कुरुम्बे बहिरन्धतमसावृते अन्तः सूर्यचन्द्रकिरणगणतेजसा प्रकाशिते लोकालोकाचलेन वलयिते लवण इक्षुसुरासर्पिर्दधि क्षीरशुद्धोदकाख्य सप्तार्णवैः परिवेष्टिते जम्बूप्लक्षकुशक्रौञ्च शाल्मलीशाकपुष्कराख्य सप्तद्वीपविराजिते रम्यकरमणकद्वारकसिंहलकैवलमलयाश्वभद्रकेतु गोभिल अवन्ध्य पुष्कर ऋषभरैवत निम्लोचनीयाम्यपारावारलङ्कासौर कृतमालाख्याष्टादशोपद्वीपविराजिते 50 कोटियोजनविस्तीर्णे अस्मिन् महति भूमण्डले सुन्दरतर चन्दन मन्दार कोविदार कुटज वटपाटल करवीर कुरण्टक कण्टकी पिप्पल कर्पूर कदली कर्जूर नारिकेल रसाल तमाल हिन्ताल कृतमाल सरल बकुल वञ्जुल पुन्नाग जम्बु जम्बीर निम्ब कदम्ब नारङ्ग लवङ्ग रुद्राक्ष इक्षु कुद्दाल बन्धूक सिन्धुवार पिचुमन्द उदुम्बर पलाश पारिजाताद्यनेकानोकः निवह निरन्तर मनोहर नन्दनवन व्रीडावह क्रीडावन विहाररत देवदानव गरुड गन्धर्व किन्नर किंपुरुष सिद्ध साध्य विद्याधर यक्ष राक्षसादि दिव्य जन निवास समलङ्कृतस्य। शीताम्भ श्वेतबिन्दु मुकुन्द मन्दर कलिङ्ग वैकङ्कत मणिशैल शक्रशैल महाकपिल महाशैल पञ्चशैल गजशैल भद्रशैल वसुधार वसुमार कुमार कालञ्जर कौञ्जर पाण्डर पुष्कर वैढूर्य पारियात्र सहस्रशिखर मयूर ताम्राभ शुखिवास सुरसहंस नागकुमुद मुकुट त्रिकूट कटु शङ्खकूट महामेघ सुमेघ सुगन्ध गन्धमादन सुपार्श्व सुक्षीण सुपक्ष कनक विराजादि नानावर्ण केसराचल शिखररत्न बीजाञ्चित भूसरोरुह कर्णिकायमानस्य 32,सहस्रयोजनोर्ध्वविस्तारस्य 14 पुरी विराजमानस्य सुवर्णमयस्य महामेरोः दक्षिणे पार्श्वे सप्तद्वीपानां मध्ये लक्षयोजनविस्तीर्णे अस्मिन् जम्बूद्वीपे भारत किं पुरुष इलावृत भद्र अश्वकेतुमाल हिरण्यकरमणक कुरुवर्षाख्यनववर्षाणां मध्ये भारतवर्षे इन्द्रकशेरुताम्रगभस्ति पुन्नाग गन्धर्व सौम्य वरुण भरताख्यनवखण्डानां मध्ये भरतखण्डे तुहिनाचल हेमकूट निषध नील श्वेतशृङ्ग गन्धमादन पारियात्राख्यैः अष्टभिः सीमाचलैर्विभक्ते महेन्द्रमलय सह्य शुक्तिमदृक्ष विन्ध्य पारियात्राख्य सप्तकुलाचलैर्वलयिते ऋष्यमूकमतङ्ग हिरण्यशृङ्ग माल्यवत् किष्किन्धाख्य महानगसमधिष्ठिते विन्ध्यारण्य दण्डकारण्य चम्पारण्य श्वेतारण्य नैमिषारण्य द्वैतारण्य गुहारण्य देवदारुवन इक्षुवन कदलिकावनाख्य दशारण्य परिमण्डिते भागीरथी भीमरथी सरस्वती गौतमी नर्मदा यमुना कृष्णवेणी वेणुका तुङ्गभद्रा चन्द्रभागा वरुणा मलापहारिणी कावेरी कपिला कौण्डिनी कृतमाला विपाशा तापिनी पूर्णिमा ताम्रपर्णी वेगवती हेमवती नेत्रावती वेत्रावती विशोका कौशिकी गण्डकी गोमुखी पिनाकिनी पुण्यदा कुमारधारा सुवर्णा पयस्विनी शुक्तिमती चक्षुष्मती पापनाशिन्यादि महानदी पवित्रिते वाराणसी प्रयाग गया पुरुषोत्तमपुरी श्रीशैल अहोबिल वेङ्कटाचल अरुणाचल घटिकाचल वृद्धाचल हस्तगिरि काञ्चीपुरी श्रीरङ्ग चिदम्बर श्रीमुष्ण कुम्भकोण जम्बुकेश्वर हालास्य तोताद्रि गजारण्य रामनाथ सेतु कन्याकुमारी वल्कल अनन्तशयन सुब्रह्मण्य रजतपीठ पाजक गोकर्ण आवर्तपुर अमरगिरि यादवगिरि करिगिरि ककुद्गिरि श्वेतगिरि नीलगिरि विमानगिरि वराहगिरि नृसिंहगिरि गोवर्धनगिरि प्रभृत्यनेकपुण्यक्षेत्र परिपाविते अयोध्या मथुरा माया काशी काञ्ची अवन्तिकापुरी द्वारावत्याख्य सप्तमुक्तिक्षेत्र समलङ्कृते रूप्यपीठकुमाराद्रिकुम्भासिध्वजेश्वर क्रोडगोकर्ण मूकाम्बाख्य सप्तमुक्तिक्षेत्राधिष्ठिते अङ्गवङ्ग कलिङ्ग काश्मीर काम्भोज कामरूप सौवीर सौराष्ट्र महाराष्ट्र बङ्गाल नेपाल मलयाल केरळ सिंहळ चोल पाञ्चाल कोसल कुन्तल ज्वाल साल्व मगध मागध मालव मत्स्य वत्स मद्र मैन्द्र सिन्धु सैन्धव आन्ध्र गान्धार लाट वराट कर्णाट द्रविड द्राविड पाण्ड्य पुलिन्द पारसीक बाह्लीक बर्बर विदर्भ केकय कुरु किरात दशार्ण हूण टेङ्कण कोङ्कण यवन शूरसेन घूर्जर विदेह छेदि भोज अवन्त्याख्य 56 देश समलङ्कृते। भिन्दिवाळदण्डभुशुण्डिनलिक मुसलचक्रलवित्रकालरात्रि दृघण बाणस्थूण शक्तितोमरपरिघपट्टासमौष्टिक कुन्तदशकण्ठकप्रासपाशमुद्गर शतघ्नीसीरगदागोशीर्ष मयूखीयापन पिनाक असिधेनुका अस्तरेळा हस्तामुक्त वज्राख्यद्वात्रिंशदायुधमण्डलमण्डितदोर्दण्ड श्रीराम जामदग्न्य दिलीप अङ्गगय अम्बरीश शशबिन्दु शिबि मान्धातृमरुद्भरत ययाति पृथुभगीरथ रन्तिदेव सुहोत्राख्य षोडश भूपाल पालिते। विशालाक्षी मीनाक्षी कामाक्षी सिंहिका शङ्करी कुब्जिका महालक्ष्मी महादेवी महाकाली पार्वती सुप्रभा भ्रमराम्बिका विन्ध्यवासिनी योगिनी भीमरूपिणी माणिक्यदेवी काद्रवेयी पूर्णिकाख्याष्टादशपीठदेवी समलङ्कृते। ब्राह्मी माहेश्वरी कौमारी वाराही इन्द्राणी चामुण्डाख्य सप्तमातृका विराजिते। यम नियमासन प्राणायाम प्रत्याहार ध्यान धारण समाध्यष्टांग योग निष्ठा गरिष्ठ वसिष्ठ विश्वामित्र गौतम पुलस्त्य पुलह अत्रि भरद्वाज भृगु जमदग्निच्यवन वाल्मीकि दुर्वास कपिल देवल मौद्गल्य कौण्डिन्य मरीचि कश्यप गार्ग्य आङ्गिरस दक्ष नारद पर्वत पराशर व्यास जैमिनि पतञ्जलि कण्व बोधायन आश्वलायन कात्यायन द्राह्यायन वैशम्पायन आपस्तम्भ जाबालि मार्कण्डेय माण्डव्य सनक सनन्दन सनत्कुमार सनत्सुजात अगस्त्य शुक शौनकाद्यनेक मुनि विराजिते। सावित्री सत्यवती दमयन्ती सुकन्या लोपामुद्रा केशिनी सुशीला अनसूया अरुन्धती प्रभृति पतिव्रता शिरोमणि सन्दोह समलङ्कृते। मनु अत्रि विष्णु हारीत याज्ञवल्क्य उशनस् आङ्गिरस् यम आपस्तम्भ संवर्त कात्यायन बृहस्पति पराशर व्यास शङ्ख लिखित दक्ष गौतम शातातप वसिष्ठादि विंशति धर्मशास्त्र प्रवर्तकैः परिशासिते। भविष्य भागवत मत्स्य मार्कण्डेय ब्राह्म ब्रह्म ब्रह्माण्ड विष्णु वामन वराह वायु अग्नि नारद पाद्मलिंग गरुड कूर्म स्कान्दादि अष्टादश पुराण प्रवीण पंडितोत्तम विराजिते। हरिश्चन्द्र नळपुरुकुत्स पुरूरव सगर कार्तवीर्याख्य षट्चक्रवर्ति परिपालिते। गीत वाद्य नृत्य नाट्य आलेख्य विशेषकच्छेद्य तण्डुलकुसुम बलिविकार पुष्पास्तरण दशनवसनाङ्गराग मणिभूमिका कर्म शयनरचन उदकवाद्य उदकाघात चित्रयोग माल्यग्रथनविकल्प केशशेखरापीडयोजन नेपथ्यप्रयोग कर्णपत्रभङ्ग गन्धयुक्ति भूषणयोजन ऐन्द्रजाल कौचुमारप्रयोग हस्तलाघव विचित्रशाकापूपभक्ष्यविकारक्रिया पानकरसरागासवयोजन सूचीवानकर्म सूत्रक्रीडा वीणाडमरुगवाद्य प्रहेलिका प्रतिमाला दुर्वाचकयोग पुस्तकवाचन नाटकाख्यायिकादर्शन काव्यसमस्यापूरण पट्टिकावेत्रबाणविकल्प तर्कुकर्म तक्षण वास्तुविद्या स्वर्णरौप्यरत्नपरीक्षा धातुवाद मणिरागाकारज्ञान वृक्षायुर्वेद मेषकुक्कुटलावकयुद्धविधि शुकशारिकाप्रलापन उत्सादनसंवाहनकेशमर्दनकौशल अक्षरमुष्टिकाकथन म्लेच्छितविकल्प देशभाषाविज्ञान पुष्पशकटिका निमित्तज्ञान यन्त्रमातृका धारणमातृका सम्पाठ्य मानसीकाव्यक्रिया अभिधानकोश छन्दोज्ञानक्रियाकल्पछलितकयोग वस्त्रगोपन द्यूतविशेष। आकर्षक्रीडा बालक्रीडनक वैनायिकी व्यायामिकी विद्याख्यचतुष्षष्टिकलाविलसितरसिकलोककमनीये। समासोक्ति पर्यायोक्ति आक्षेप व्याजस्तुति उपमेयोपमा अनन्वया अतिशयोक्ति परिकर अप्रस्तुत प्रशंसा रूपक परिणाम सन्देह भ्रान्तिमद् उल्लेखन अपह्नव उत्प्रेक्षा स्मृति साम्ययोगिता दीपक प्रतिवस्तूपमा दृष्टान्त सहोक्ति व्यतिरेक निदर्शन श्लेष उपमा विनोक्ति अर्थान्तरन्यास विरोध विभावना विशेषोक्ति विषम उद्योग अधिक अन्योन्य कारणमालिका एकावली व्याघात सूक्ष्म उत्तरमाला दीपक काव्यलिंग अनुमान सार यथासंख्य अर्थापत्ति पर्याय परिवृत्ति परिसंख्य विकल्प समुच्चय समाधि प्रत्युन्नीत प्रतीप विशेष मीलन सामान्य सत्य असंगत तद्गुण व्याजोक्ति वक्रोक्ति स्वभावोक्ति भातिक उदात्ताख्य पंचषष्टि काव्यालंकार विचक्षण दक्ष लक्ष परिवीक्षिते। कनकाङ्गि रत्नाङ्गि गानमूर्ति वनस्पति मानवति तानरूपि सेनापति हनुमतोडि धेनुक नाटकप्रिय कोकिलप्रिय रूपवति गायकप्रिय वकुलाभरण माया माळव गौळ चक्रवाक सूर्यकान्त हाटकाम्बरि झङ्कारध्वनि नटभैरवि कीरवाणि खरहरप्रिय गौरी मनोहरि वरुणप्रिय मार्गरञ्जनि चारुकेशि सारसाङ्गि हरि काम्भोज धीर शङ्कराभरण नागानन्दिनि यागप्रिय रागवर्धनि गाङ्गेयभूषणि वागधीश्वरि शूलिनि चलनाट सलग जलार्णव झलवराळि नवनीत पावनि रघुप्रिय गवाम्भोधि भवप्रिय शुभपन्तुवराळि षड्विधमार्गणि सुवर्णाङ्गि दिव्यमणि धवलाम्बरि नाम नारायणि कामवर्धनि रामप्रिय गमनाश्रम विश्वम्भरि श्यामलाङ्गि षण्मुखप्रिय सिंहेन्द्र मध्यम हेमवती धर्मवती नीतिमती कान्तामणि ऋषभप्रिय लताङ्गि वाचस्पति मेचकल्याणि चिताम्बरि सुचरित्र ज्योतिस्वरूपिणि धातुवर्धनि नासिकाभूषणि कोसलरसिकप्रियाख्य द्वासप्ततिमेळकर्तरागानुरञ्जिते। ऋग्यजुस्सामाथर्वादि चतुर्वेदैः ईशकेन कठप्रश्नमुण्डकमाण्डूक्य तैत्तिरीय ऐतरेय छान्दोग्य बृहदारण्यक ब्रह्मसूत्रादिवेदान्तैः शिक्षा व्याकरण छन्दो निरुक्त ज्योतिष कल्पादिवेदाङ्गैः न्यायव्याकरण मीमांसा सांख्ययोग आगम काव्यालंकार नाट्यवैद्यकादि विद्याभिः निषद्यायमान निरवद्य विद्वज्जन विद्योतिते। कवेरकन्यका कमनीय परिपूत तुङ्गातरङ्ग परम्परा परिगत पूत पवमान परिस्पन्द परम पावन प्रचुरतर निखिल सस्य समृद्ध समेधमान कर्णाट जनपदाधिष्ठान सह्याभिधान गिरिवरिष्ठस्य उपरिभागे अधोभागे दण्डकारण्ये रामब्रह्म प्रजापति परशुरामादिक्षेत्रेषु मध्ये क्षेत्रे शङ्खचक्रगदाशार्ङ्गनन्दकाख्य पञ्चमहायुधधरस्य दिव्यनवरत्नखचित किरीटहार केयूरनूपुर मकरकुण्डल कौस्तुभ कङ्कणाङ्गदाङ्गुलीयक प्रमुख प्रस्फुरदप्राकृत भूषणावली विभूषितस्य चतुरानन पञ्चानन षडानन सहस्रानन सहस्रलोचन प्रमुख सकल सुरासुर विसरशिरस्तटी विराजमान मुकुटतटाघटित दिव्यरत्न मरीचि नीराजितोपान्त चरणाम्भोरुहस्य। प्रह्लाद नारद पराशर पुण्डरीक व्यास अम्बरीश शुक शौनक भीष्म दाल्भ्य रुग्माङ्गद अर्जुन वसिष्ठ विभीषण बलि हनुमदाख्य षोडश महाभागवत विमलतर हृदयान्तराळ निरन्तर निरर्गल दोला विहार समासक्तस्य गर्भस्थानेककोटिब्रह्माण्डमण्डलस्य वसिष्ठभृगुपुलस्त्य पुलः क्रतुमरीचि अत्रि दक्ष आङ्गिरसोत्तरसंज्ञकैः नवब्रह्मभिः संस्तूयमानस्य निखिललोकानुग्रहबुद्ध्या स्वीकृतनानावतारस्य आवाहन आसन अर्घ्य पाद्य आचमन मधुपर्क वस्त्र उपवीत गन्ध पुष्प धूप दीप नैवेद्य प्रदक्षिण नमस्कार पुष्पाञ्जल्याख्य षोडशोपचार पूजा समर्पण सन्तुष्टस्य क्षीरसागरान्तर रमणीय मण्टपान्तराळ भोगि भोगतल्पे श्रीभूभुजवल्ली संश्लेषणाक्रान्त पीनस्तनाम्भोरुहपत्रावळी लाञ्छितो स्थलस्य चराचरात्मक निखिल प्रपञ्च निर्माण कपटनाटक सूत्रधारस्य श्रीमद्भगवतो लक्ष्मीनारायणस्य नाभिसरोजसमुद्भूतस्य शारद नीरद पारद सच्छाय वाग्देवता निरर्गल निरन्तर विहरण विलास भवनाय मानवदनारविन्दस्य सरसतर सारसि निकर भासुर मानस सरोवर विहरण लालस मानस राजहंस वाहनस्य श्रीभगवदाज्ञया देवतिर्यङ्मनुष्यादिसकलजगत्सर्जनकर्मणि प्रवर्तमानस्य आद्यब्रह्मणः प्रथमपरार्धे 50 वत्सरेषु अतीतेषु द्वितीयपरार्धे प्रथमवर्षे प्रथममासे प्रथमपक्षे प्रथमदिवसे अहनि द्वितीये यामे तृतीये मुहूर्ते 14 घटिकायां प्रथमप्राणायामकाले पार्थिव कूर्म प्रलय अनंत श्वेतवराह ब्राह्म सावित्राख्य सप्तकल्पानां मध्ये श्वेतवराह कल्पे स्वायंभुव स्वारोचिष उत्तम तामस रैवत चाक्षुष वैवस्वत सूर्य सावर्णि दक्ष सावर्णि ब्रह्म सावर्णि धर्म सावर्णि रुद्र सावर्णि वेद सावर्णि इन्द्र सावर्ण्याख्य 14 मन्वन्तराणां मध्ये वैवस्वत मन्वन्तरे कवि विपश्चित् सुशान्त रुचि पुरुजित् विभूति मनोजव पुरन्दर बलि अद्भुत शान्त धृष्ट ऋतुधाम शुच्याख्य 14 मध्ये पुरन्दर नामक इन्द्र समये 27 महायुगेषु अतीतेषु 28तमे 20सहस्रान्वित 40 लक्षाब्दे महायुगे कृतत्रेताद्वापरकलियुगाख्य चतुर्युगाणां मध्ये 28सहस्रोत्तर 17 लक्षाब्दे कृतयुगे 96सहस्रोत्तर 12 लक्षाब्दे त्रेतायुगे 64सहस्रोत्तर 8 लक्षाब्दे द्वापरयुगे च समतीते 32सहस्रोत्तर 4 लक्षाब्दे वर्तमाने कलियुगे प्रथमपादे मत्स्य कूर्म वराह नारसिंह वामन भार्गव राम कृष्ण बुद्ध कल्क्याख्य दशावताराणां मध्ये बुद्धावतारे युधिष्ठिर विक्रम शालिवाहन विजयाभिनन्दन नागार्जुन कलिभूपाख्य षट्चक्रवर्तिशकानां मध्ये शालिवाहन शके ब्राह्म दैव पित्र्य प्राजापत्य बार्हस्पत्य सौर चान्द्र सावन नक्षत्रमानाख्य नवमान मध्ये परिगणितेन सौरमानेन प्रवर्तमाने प्रभव विभव शुक्ल प्रमोदूत प्रजापति आङ्गिरस् श्रीमुख भाव युवधाता ईश्वर बहुधान्य प्रमाथि विक्रम वृष चित्रभानु स्वभानु तारण पार्थिव अव्यय सर्वजित् सर्वधारि विरोधि विकृति खर नन्दन विजय जय। मन्मथ दुर्मुख हेमलम्ब विलम्ब विकारि शार्वरिप्लव शुभकृत् शोभन क्रोधि विश्वावसु पराभव प्लवङ्गकीलकः सौम्य साधारणविरोधकृत् परिधावि प्रमादि आनन्द राक्षस अनल पिङ्गल कालयुक्ति सिद्धर्ति रौद्र दुर्मति दुन्दुभिरुधिरोद्गारि रक्ताक्षि क्रोधनक्षयादि षष्टि संवत्सराणां मध्ये संवत्सरे दक्षिणायन उत्तरायणयोर्मध्ये अयने वसन्त ग्रीष्म वर्ष शरद हेमन्त शिशिरादि षड्ऋतूनां मध्ये ऋतौ मेष वृषभ मिथुन कटक सिंह कन्या तुला वृश्चिक धनुस्मकर कुम्भ मीनादि द्वादश राशीनां मध्ये अर्के चैत्र वैशाख ज्येष्ठ आषाढ श्रावण भाद्रपद आश्वयुज कार्तिक मार्गशीर्ष पुष्य माघ फाल्गुणादि द्वादशमासानां मध्ये मासे शुक्लकृष्णपक्षयोः मध्ये पक्षे प्रतिपद्वितीया तृतीया चतुर्थी पञ्चमी षष्ठी सप्तमी अष्टमी नवमी दशमी एकादशी द्वादशी त्रयोदशी चतुर्दशी पौर्णिमा अमावास्यादि पञ्चदशतिथीनां मध्ये तिथौ भानु सोम मङ्गल बुध गुरु शुक्र मन्दवासरादि सप्तवासराणां मध्ये वासरे अश्विनी भरणी कृत्तिका रोहिणी मृगशिरस् आर्द्रा पुनर्वसु पुष्या आश्लेषा मघा पूर्वफल्गुणी उत्तरा फल्गुणी हस्ता चित्रा स्वाति विशाखा अनुराधा ज्येष्ठा मूला पूर्वाषाढा उत्तराषाढा श्रवणा धनिष्ठा शतभिषा पूर्वाभाद्रा उत्तराभाद्रा रेवतीत्यादि सप्तविंशतिनक्षत्राणां मध्ये नक्षत्रे विष्कम्भ प्रीति आयुष्मान सौभाग्य शोभन अतिगण्ड सुकर्म धृति शूल गण्ड वृद्धि ध्रुव व्याघात हर्षण वज्र सिद्धि व्यतीपात वरीयान् परिघ शिव सिद्ध साध्य शुभ शुक्ल ब्रह्म ऐन्द्र वैधृतीत्यादि सप्तविंशति योगानां मध्ये योगे भव बालव कौलव तैतिल गरज वणिक् भद्र शकुनि चतुष्पात् नागवान् किंस्तु घ्नेत्यादि एकादशकरणानां मध्ये करणे अस्मिन् शुभमुहूर्ते। Thousands of free Sanskritam stories in Sarala Sanskritam as picture videos, comic books, audio books and story books. Visit gurukula.com.